భక్త సంకల్పాన్ని పలకాలి. శ్రీహక్కాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వ విఘ్నోపశాంతయే. శ్రీ గోవింద గోవింద గోవింద. అథ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయ ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్థే శ్రీ శ్వేతవరాహ కల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే ఆదివరాహక్షేత్రే వెంకటాచలే కళ్యాణమండపే భగవత్ భాగవత ఆచార్యాణాం సన్నిధౌ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీమతే అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీ భూ నీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేరునని, మీ కుటుంబ సభ్యుల పేరునని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాసస్వామినః వైవాహిక కళ్యాణ మహోత్సవం ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. भगवतः कर्मण भगवतानुगृहीतो भगवतानुध्यातो भगवन्ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवा ननु मन्यतां प्राणानायम्या
अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परमयोः विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनीला समेत श्री श्रीनिवास स्वामिनः लोककल्याणार्थं वैवाहिक महोत्सवाग्यङ्कर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरणशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याः वाचनाख्यङ्कर्म करिष्यन्नादो निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेन आराधनाख्यञ्चकर्मणि तरङ्गकरकाराधनं करिष्ये ओम धाराशुरप्तशुडमानशेषुरत्तरित्यपरिपूरितेषु अपोऽभिगृह्णन् प्रतिमादयिष्ये गृह्णामि सत्तागं सुदृगं सुधर्मा इदमापश्यमा शुभतमा शान्ता शान्तरमा शुभा शुभतमा पूता पूततमा पुण्याः पुण्यतमा मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः ये देशतं वरुणये सहस्रं यज्ञिया पाशापितरा पुत्रा तेभ्यो न इन्द्रस्य विदोद विष्णुर्विश्वे देवा मञ्जन्त मरुतस्तस्या अस्मिन् कुम्भे ओं वरुणमावाहयामि ओं प्रचेतसमावाहयामि ओं रक्ताम्बरधरमावाहयामि ओं यातस्पतिमावाहयामि वरुणाय नमः आसनं समर्पयामि वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि कुटोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् आदौ निर्विघ्नेन प्रथमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं सिंहचक्रसमन्वितं जयापदं शृङ्गकेतं सुपुत्रसवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् आग्नेयस्मात् जामहे त्वा विश्वे सदात्तं महितो न शम्भो वैराजन्ते दुहदन्निधत्तां प्रेष्यामदेशो विबधानामनादर्यामे सस्तान्तनितां दधातु पद्माकारमण्डले बुम्भोः विश्वक्सेनमावाहयामि बुम्भुवः शान्तमावाहयामि बुं शुभः हरमावाहयामि बुम्भुर्भुवः स्वः अमितमावाहयामि नित्यानुवाचनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जयामावाहयामि सूत्रपति जयासमेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि विश्वक्सेनाय नमः गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्मात् नान्यमपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रशमाप्य च कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिरनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापतिप्रियतां प्रियतां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु गीतयः शुभानि वर्धन्तां वर्धन्तां शुभानि अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य वागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्यति यतो व्रतानि पुष्पसे इन्द्रस्य यद्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवे चक्षुरादतं तद्विप्रासो विपुण्यमो जाग्रवागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तुरस्य द्रविणोदास्य नरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्नो द्रविणोधारा आसते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्भट्कुर्वीदोपव्यशं यदा मयि सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेद यत्कारी स्यात् पुण्याः एव कृते ओं भूः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सर्वोपकरणशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्त पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृतश्रमा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु ओं भूः पूर्वोक्तकर्मणि पूर्वोक्तयजमानाय पुण्याहं स्वस्तिं भवन्तो कर्मणि स्वस्ति ऋद्ध्यास्महव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्नो अस्तु अनुराधान हविषा वर्धयन्तः सितञ्जैवेम सरतः समीराः ओं भूः कर्मणि पूर्वोक्तयजमानाय पुण्याहं ऋद्धिं भवन्ते कर्म ऋध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे योमशिवतमोरसस्तस्य भादयते हनः मुसदीनवमातरः तस्मा अरङ्गमाममो यस्य क्षयाय जन्वथ आपो जनयथा जनः
हिरण्यवर्णाश्रुतयप्पावकायाशुजातकस्य भोजास्मिन्द्रः पवमानस्वर्जनः पवित्रेण विदर्शनिः यः पोतः स पुनातुमा पुनन्तु मा देवजनाः पुनन्तु मनबोधिया पुनन्तु विश्व आजमः जातवेदः पवित्रपदे पवित्रेण पुनाहिमा शुक्रेण देवदीत्यते अग्ने कृत्वा क्रतुकं वृणु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्ये भक्मे स्तनवो वीतपृष्ठाः त्वया मदन्तस्य तमार्त्येषु वयज्ञस्यामपतयोरयीनाम् वैश्वानरो रश्मिभिर्मापणातु वातः प्राणिने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः हर्तावनी यज्ञये मा पुनीताम् बृहद्भिः सवितस्त्रुभिः वरशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यं कुशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमाने दध्येति ऋषेभिः सम्भृतकं रसम् सर्वकं सपूतमस्यादि सुदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतकं रसम् तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधूदकं पावमानी स्वस्त्यजनीः सुदुःखाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं पावमानीर्तिशन्तनः यमन् लोकमथामं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः अपमानी स्वस्त्यजनीः सुदुःखाहि घृतश्चितः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तु मा प्राजापत्यं पवित्रम् शतोत्यामकं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्सु नीते सह मा पुनातु सोमस्वस्त्या वरुणस्समीच्या यमो राजा प्रमृणाभिः मा जातवेदा मूर्जयन्त्या पुनातु तच्छंयोरावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातभेषजं छिन्ना अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्रात्यान्तिषि देवार्तयो मार्जयन्तां दक्षिणायान्तिषि मासाः पितरो मार्जयन्तां प्रतीत्यान्तिषि पशवो मार्जयन्तामतीत्यां दिस्यापवोषधयो वनस्पतयो मार्जयन्तामूर्ध्वायान्तिषि यज्ञः संवत्सरो यज्ञपधर्मार्जयन्तामदोधराधरैर्नायेभ्यो मार्जयन्ताम् अनोरणीयान् महतो महीयानात्मा गुहायां निहितोऽस्य जन्तोः समकृतुम्बस्य दिवेतशोको धातुप्रसादान् महिमानमीशं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोका येषु चरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता अतः समुद्रा गिरयश्च सर्वेऽस्मात् स्यन्तं ते सिन्धवः सर्वरूपाः अतश्च विश्वावोषधयो रथा ऋषद्मा रसद्रुतसत्योमसद्जा गोजा अर्धजा अद्रजा अर्धं बृहत् वरुणाय नमः विश्वक्सेनाय नमः पुनः पाजर्घ्याजमनीं समर्पयामि वरुणाय नमः विश्वक्सेनाय नमः यथा सुखं यथा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च
शिरबन्धनदेवताराधनं करिष्ये ओम यमर्पयन्ति मणयो हविर्योजो हि दानरविधा विराजन्ने तम्मयदोषायस्याननाग्नं विपिनानि वदन्तु ओम शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्रदेवताय नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पुष्पाणि समर्पयामि कुटुम्बहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि ओम स्वस्ति नो मिमीतामश्विना भग स्वस्ति देव्यदेतर निर्वणाः स्वस्ति पूषा असूरो दधातुन स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तये वायुं प्रमामहे सोमं स्वस्ति भवानस्य यस्पतेः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तया आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसूरग्निः स्वस्तये देवा मन्त्रभव स्वस्तये स्वस्ति नो रुद्रः पात्तं भासः स्वस्ति मित्रावरुणा स्वस्ति मध्ये रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अदिते कृधि स्वस्ति मन्धामनूजनेम सूर्याचन्द्रमधा विमा पुनर्दधताग्नादाजानदा सङ्गामेमहि स्वस्त्यजानन्तार्क्षमरिष्टनेमिं महद्भूतं वायसन्देवतानाम् असुरग्नमिन्द्रासकं समत्सु बृहत्यशोणावामिवारो हेम अम्भोमुचामाङ्गिरसङ्गयं स्वस्त्यात्रेयं मनासा चतार्क्ष्यम् प्रयातवानिशरणं प्रपद्ये स्वस्तिशं बाधे स्वभायन्नो अस्तु शुभागुं शुभाम्
कोटि ब्रह्मांड नायकस्य श्री भूनिला समेत श्रीनिवास स्वामिनः वैवाहिकोत्सव कर्मांगमोपासनाग्नुवाघारं कर्म करिष्ये। ओम ये तोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा वृद्धांशं शुद्धासीर्वान्मक्त। ओम मयि देवात्रिविनमाजिरन्तां मय्याधेरस्तमयदेवभूतिः होता रावणयन्त पूर्वेरिष्टास्यामतनवासमीनाः मह्यं युदन्तममयान हव्याकोति सत्यामन सोमे अस्तु। ये नोमानिका आङ्कतवच्चनाहं विश्वे देवासो अधिपूजतामि देवी षडर्वे रणकृणोद विश्वे देवास यहवीरयत्थं महास्महि प्रजयामातनोभिर्मारधामत्वशते सोमराजन् उद्धन्यमानमस्या अमेध्यमपपापानं यजमानस्य हन्तु शिवानः सन्तु प्रतिशश्चतस्रश्चन्नो माता पृथिवी तोकसाता जातवेदो भवनस्य नेतयः सञ्जतपसो यज्ञनिश्यते अग्निमश्वत्तादिहं यवाहकं शमे गर्भाञ्जनयन्योमयो भूः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवेदः प्रसुभा ब्रह्मजिज्ञानं प्रथमं पुरस्तात् विषीमतस्तुरुजो वेन आवः स बुद्धिया पुपमा अस्य विष्टा सतश्च यो नमसतश्च वमः ओं भू ब्रह्माणमावाहयामि ओं भो प्रजापतिमावाहयामि ओं समपितामहमावाहयामि ओं भूर्भुवस्सुवः हिरण्यगर्भमावाहयामि ब्रह्मणे नमः गीतमासनं सोमो धेनुकं सोमो अर्वन्तमाशकं सोमो वीरङ्गर्मञ्जन्तरात् साधन्यं विदित्यकं सुभेगं तिस्रवणं ज्योतिराज तस्मै ओं भूस्वममावाहयामि ओं भुवर्यज्ञाङ्गमावाहयामि ओं सवरिन्दमावाहयामि ओं भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्य गीतमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्णे यजमानोऽस्तु सप्तर्षीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्य सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावर्धयित्वन्नागस्य पुष्णे यजमानोऽस्तु सप्तर्षीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रोक्ष्य पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्थः परशरस पवित्रे स्तो वैष्णव्यो देवसविदप्रसव पुनः तच्चित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरावो देवीरग्रे भवो अग्रे गवोऽग्रिमं यज्ञं नयताग्रे यज्ञपतिं धत्त युष्मानिन्द्रो वृणीतपुत्रतूर्ये योऽयमिन्द्रमवृणीर्थं पुत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि गन्धर्वोऽश विश्वावतर्विश्वस्वामी हृदयेदितः ब्रह्मन्नवप्रणेष्यामि यजमानवाचं यच्चाप्रणय यज्ञं देवतावर्धयित्वन्नागस्य पुष्णे यजमानोऽस्तु सप्तऋषीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रणया सोमापप्रणेष्यामि यजमानवाचं यच्चाप्रणय यज्ञं देवतावर्धयित्वन्नागस्य पुष्णे यजमानोऽस्तु सप्तऋषीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धेः ओं प्रणया को वः प्रणयत समप्रणयित्वापो देवी प्रणयानि यज्ञकं सुखं साधयन्तुनः इदं वदन्ति कृतमुष्टामुदाकसहस्रपोषं यजमाने न्यञ्चतीः को वो यनक्त सवो यनक्त संविहन्तान्ते वीरवशपात्राणि देव यज्ञायै प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमावाहयामि प्रजापतिमावाहयामि ब्रह्माण्डमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मृतावाहयामि रुद्राणावाहयामि अपावुपस्पृश्य श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि स्तनावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि वैवाहिकयज्ञमावाहयामि यज्ञदेवतविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्ञभागे प्रजापतये दृष्टिर्वमामि ब्रह्मणे दृष्टिर्वमामि इन्द्राय दृष्टिर्वमामि अग्नये दृष्टिर्वमामि सोमाय दृष्टिर्वमामि अग्नये दृष्टिर्वमामि सोमाय दृष्टिर्वमामि अग्नि सोमाभ्यां दृष्टिर्वमामि प्रजापतये दृष्टिर्वमामि ब्रह्मणे दृष्टिर्वमामि इन्द्राय दृष्टिर्वमामि वसुभ्यो दृष्टिर्वमामि मरुद्भ्यो दृष्टिर्वमामि रुद्रेभ्यो दृष्टिर्वमामि अपवस्पृश्य श्रीमहाविष्णवे दृष्टिर्वमामि बृहत्पतये दृष्टिर्वमामि मित्राय दृष्टिर्वमामि वरुणाय दृष्टिर्वमामि आदित्येभ्यो दृष्टिर्वमामि अश्विभ्यां दृष्टिर्वमामि पूष्णे दृष्टिर्वमामि कक्षाय दृष्टिर्वमामि कक्षदेवतसोमाय दृष्टिर्वमामि वैवाहिक यज्ञाय दृष्टिर्वमामि यज्ञदेवतविश्वेभ्यो देवेभ्यो दृष्टिर्वमामि सर्वदेवेभ्यो दृष्टिर्वमामि आद्यं तर्पितस्त्रयामि जलं तर्पितस्त्रयामि अग्ने द्योतरसि समितस्य स्वाहा अमृतमजमारुणमसि अन्तरितमृक्षोऽन्तरिता अरातयः प्रतिष्ठकमृक्षं प्रतिष्ठा अरातयः चित्तदिस्थापना तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापना तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा देवस्वाजपदापना तच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिदो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य
अक्षत आज्यतुर्भिर्मामे अग्निष्टगाधेन वसन्त्मेका च शतं च सहस्रं च आयुतं च नियुतं च प्रगितं च अर्पतं च न्यत्पुनं च समुद्रस्य मध्यं च तस्य परार्थस्येमामि अग्नयिष्टगाधेन वसन्तु इन्द्राय नमः अग्नये नमः यमाय नमः निरुतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सुहोजसे नमः जराप्रभवे नमः विसर्पिणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्वा हनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसुभा षष्टिशतसहस्राण्यगितमक्षयमर्बुदमानय अयन्तयित्म आत्मा जातवेदस्तेनेद्यस्वभर्तस्वजेतवर्तयिदास्मान् प्रजयापजबरब्रह्मवर्चसेनान्नात्येन समेधय स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निशोमाभ्यागु स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपवुपस्पृश्य श्रीमहाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा स्वभ्यागु स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवता सोमाय स्वाहा वैवाहिकयज्ञाय स्वाहा यज्ञदेवता विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिहार्याचरं सावित्र्या गृहीत्वा जुक्त्वा व्याहृतेर्जुहोते ओं भूस्वाहा ओं भवस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः महिमाहिमोच्चपकर्माङ्गमोपासनाग्नवाघारान्ते स्वरमन्त्राक्षरक्रियादोषप्रायश्चित्तार्थमतो देवादि वैष्णवहोमं होष्ये अदितेन मन्यस्व हनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितप्रसुवा ओं मतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधानितथे पदं समूढमस्य मागं सुरे स्वाहा त्रीणि पदापिचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति यतो व्रतानि पुष्पशे इन्द्रस्य गित्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरजः दिमेव चक्षुनातरग् स्वाहा तद्विप्रासोऽपि पञ्चमो जाग्रमागं सस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्व स्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितप्रासामीः तस्याग्ने भाजये हमा मोद प्रमोद आनन्दः मुष्कयोर्निहितः सपः श्रुत्वेव गामस्य तृप्यानि संज्ञानं विज्ञानं प्रज्ञानं जानतभिजानते संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयोपसीय आयत्सम्भूतं भूतं चित्रः केतुप्रभानाभान् सम्भाने ज्योतिष्मागस्तेजस्मा नादमग्रस्तपन्न भेदपन्ने रोचनो रोचमानः शोभनः शोभमानः कल्याणः श्रियमेवावरुन्धे शीते वादे पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः क्षेममेवावरुन्धे चक्रं बिभ्रति इन्दिरावसुमतिः संशोभिपार्श्वद्वयं केयूराङ्गतहारकुण्डलधरं पीताम्बरं कौस्तुभं दीप्तं विश्वधरं विभुं सुभक्षविलसत् श्रीवत्सजिह्नं भजे अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रजमानस्य महाजलौघस्य मध्ये परिभ्रममाणानाम् अनेककोटिब्रह्माण्डानां एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कारमहदौ व्यक्ताख्य सप्तावरणीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तनातल रसातल महातल पातालाख्य सप्तलोकानां ऊर्ध्वभागे
भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानारायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पदन्तसार्वभौमसुप्रतीकाख्य अष्टदिक्दण्डिशुण्डादण्डोत्तम्भिते अमरापते तेजोपते संयमने रक्षोपते सिन्धुपते गन्धवत्यलकापते किशोपतेत्यष्टदे मपुनी विराजिते इन्द्राग्नेयमनिर्णितिवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाजलवलयिते लवणेक्षुसुरासर्पितक्षेरसुत्तोदकाख्य सप्तार्णवपरिवृते जम्भोप्लक्ष कुचक्रौञ्च शाकजालमलिपुष्पराख्य सप्तत्मी पद्मीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यपारियात्राख्य सप्तकुलपर्वत विराजते भारतिकिम्बुरुषहारीलावृतभद्राश्वकेतकमालक हिरण्यक्रमणककुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे मम अनेकजन्मसु यह जन्मनि च एतत् क्षणपर्यन्तं बाल्ययौवनकौमारवार्तिकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्तदुरिदक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहिता धामातपसङ्घातकालसूत्रादिविविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्या तनै सूर्यमण्डलपर्यन्तं कृतरासेन वर्षसहस्रावधाने एकैकदिनापकर्षणक्रमेण सर्वनास्यपकर्षणसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृताग्निष्टोम अतिरात्राप्तोर्यामशान्तपणवाजपेयपुण्डरीकाश्वमेधादि शतकृतपुण्यफलावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विधा मोक्षफलसिद्ध्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य परव्यूहविभव अन्तर्यामि अर्चावतारस्वरूपस्य श्रीभूनिलासमेत श्री श्रीनिवासस्वामिनः श्रीमिखनोमनीन्द्रमदानसारविर्भृग्मादिभिर्मन्वादिभिर्वसिष्ठादिभिः दिव्यमहर्षिभिः रक्तकुक्यधर्मपुराण इतिहासकल्पोक्त सकलफलावाप्यर्थं कन्यादानं करिष्ये। ओम् अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य सिंहचक्रशार्ङ्गकौमोदगी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस भगवतशास्त्रप्रकारेण आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रपरान्वित भारद्वाजगोत्रोद्भवस्य परव्यूहविभव अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रपरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो क्रियातिवशात् उत्पत्तिस्थितिलयकारणभूषस्य श्रीमहाविष्णोः परमासुदेवशर्मणः पौत्राय आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रमरान्वित भारद्वाजगोत्रोद्भवस्य समस्तदेवता निकुटमकुटमणिगण विसृम्भितपादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गीरसमारहस्पत्य भारद्वाजत्रयारुषेय प्रमरान्वित भारद्वाजगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहारकेयूर दिव्याभरणभूषिताय दिव्यपीताम्बरधराय दिव्यमाल्योभिः शोभिताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिने भार्गवस्यमन आप्नुवान और्ववेदलपञ्चारुषेय प्रमरान्वित भार्गवसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः वक्षस्थलनिवासिनीं अयोनिजां भृगोः सङ्कल्पतनयाम् उत्तरफल्गुणी नक्षत्रे कन्यारासौ जातायां श्री श्रीनेमीनाम्नीमिमां कन्यां दास्यामि ऋग्यजुस्सामाधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणे ध्रुवत्रयारुषेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना सम्मोहन संसेवितपादारविन्दां श्रीमहाविष्णोः अत्यन्तमनोहरीं अत्यन्त सौन्दर्यवतीं बहु श्यामलाङ्गीं कश्यप प्रजापतेः सङ्कल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री
భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి కన్యాం కనక సంపర్ణాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకజయేర్షయ కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేత్ ప్రయతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్యः సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః కన్యాదానముహూర్తः సుముహూర్తో అస్తు
प्रजापतिः सोमगुं राजानमसृजता तन्त्रयो वेदान्वसृज्यन्ता तान् हस्ते कुरुता अधः सीता सावित्री ध्रुवन्ते राजा वरुणो ध्रुवन्ते मो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् श्रीदेव्यै नमः माङ्गल्यधारण मुहूर्तः सुमुहूर्तो अस्तु ॐ प्रजापतिः सोमगुं राजानमसृजता तन्त्रयो वेदान्वसृज्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री ध्रुवं ध्रुवेण हविषाभिषोमं मृजामसि अथात इन्द्रः केवलेर्विशो बलिहृदस्करते भूदेव्यै नमः माङ्गल्यधारण मुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु वैवाहिकोत्सवकर्माङ्गमोपासनाग्नौ प्रधानहोमं करिष्ये अतिथेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवेद प्रसुमा अग्निरेद प्रथमो देवतानागं सोऽस्य प्रजामुञ्चनमृत्यपाशात् तदयकं राजावरणो न मन्यतां यथेयक्स्त्री पौत्रमकन्नरोधात् स्वाहा इमं मे वर्णस्त्रुदेहवमत्याजमृडया तामवस्युराजये स्वाहा तत्त्वायामि ब्रह्मणा वन्दमानसदाशास्ते इनमानो हविर्भिः अहेणमानो वर्णे हवोद्दर्शकं समान आयुप्रमोषे स्वाहा तन्नो अग्निवर्णस्य विद्वान् देवस्य हेडोपया सज्येष्ठाः यजिष्ठो बन्धितमस्सोषडानो विश्वान् वेषागं सिप्रमध्यस्मत् स्वाहा सत्वन्नो अग्ने मम भवति निदिष्टो अस्यापशतो व्यष्टो अवयक्ष्मण वर्णकमृडानो वेहमृडेकमुदहवो नयेति स्वाहा तमग्ने अयास्या सन्मनसा हितः अयासन हव्यमोहिते जानो देहिमेषटिक स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भवस्व स्वाहा
अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमुनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोच्चपकर्माङ्गमुपासनाग्नौ लाजहोमं करिष्ये अदितेन मन्यस्मा अनुमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवसमिदप्रसुमा इमान् लाजानामित्यभिघार्या ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधेनागुम्रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृताकुम् अनु विश्वामुदत्मया वयन्धारा बुधन्या इवा अतिगाहे महिद्विषः इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातयो मम स्वाहा उदायुषा स्वायुषो दोषधेनागुम्रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृताकुम् अनु इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् इयन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः श्री श्रीनिवासस्वामिनः वैवाहिकोच्चपकर्माङ्गमुपासनाग्नौ सर्वप्रायश्चित्तार्थं मतो देवादिवैष्णवहोमं करिष्ये अदितेन मन्यस्मा अनुमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवसमिदप्रसुमा अतो देवा अवन्तनो यतो विष्णुर्विक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विक्रमे त्रेधानदधेपदं समूढमस्य वागुं सुरे स्वाहा त्रीणि पदा विक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यति यतो व्रतानि पुष्पशे इन्द्रस्य युज्यस्सखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीमचक्षुणातिरग् स्वाहा तद्विप्रासो विपण्यमो जाग्रवागं सस्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ सुवस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकोच्चपकर्माङ्गमुपासनाग्नौ कर्मसात् पुण्यार्थमुपरिष्टारन्त होमं करिष्ये अदितेन मन्यस्मा अनुमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवसमेतप्रसुमा यदस्य कर्मणोत्यदेरजं यद्वाण्यनिमहाकरम् अग्निष्टस्पृष्टकृतितान् सर्वग्स्पृष्टकं सहदङ्गरो तस्माहा अग्नये स्पृष्टकृते हुताहुतेनां कामानाकं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमवस्मै स्वाहा अग्नये सृष्टिकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा येधोऽस्येति धीमहि स्वाहा समितसितेजोमयितेः स्वाहा यवस्य धीमहि मृत्योर्मे माहि स्वाहा सूर्यस्य धीमहि चक्षुर्मे माहि स्वाहा सोमस्य धीमहि चित्तं मे माहि स्वाहा वायोर्धीमहि प्राणान्मे माहि स्वाहा ब्रह्मणो धीमहि बुद्धिं मे माहि स्वाहा सप्तदे
పెడమరలి నవ్వినే పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు, బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు, తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు, తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి